ॐ गणानाहं त्वा गणपतिं हवामहे कविं कवीनाभवश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसाधनम् ॐ श्रीमहागणपतये नमः। ॐ हिरण्यवर्णां हरिणीं स्वर्णरस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनभगामिनी यस्यां हिरण्यं विन्देयं रामस्वं पुरुषानहं वस्वपूर्वामृतमध्यावस्तिनादप्रबोधिनी श्रियन्देवी पक्वदे श्रीरमादेवी जुषतां तां सोऽस्मितां हिरण्यप्राकारामात्रां ज्वलन्तीं पुत्रां तर्पयन्तीं मे सुदां पद्मवर्णां तामिहो पक्वदे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्ते श्रियल्लोके देवजिष्ठामुधारां तां पद्मिनीमीं शरणमहं प्रपद्येह लक्ष्मीर्मेनस्य तां त्वावृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तर्क्षोदबिल्वः तस्य फलानुशान्तमायान्तरायाश्च भाग्याः लक्ष्मीः उपैतुमां देवसहकीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मि कीर्तिमृद्धिं दधातु मे क्षिप्तिवासामलां ज्येष्ठाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नद मे गृहात् गन्धद्वारां दुरादरिणां नित्यपुष्ठां करीशिनीः ईश्वरीगुं सर्वभूतानां आमिहो बह्वजे श्रियं मनसः काममाहोदिं वाच सत्यमसीमहि यदूनां रूपमन्नस्य नदि श्रीश्रय कायसः गद्धमेन प्रजा भूता वै सम्भवगद्धमा श्रियं वासै मे कुले मातरं पद्ममालिनी आपश्यन्ति स्निग्धानचिकेतवसमे गृहे न च देवी मातरकृष्यं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं स्वर्णाः हेममालिनीं सूद्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रायकरिणीं यष्टिं पिङ्गलाहां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां प्रभासां साज्ज्वलन्ते श्रियल्लोके देवजुष्ठामुधारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वावृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलान्तमायान्तरायाश्च भाग्या अलक्ष्मीः उपैतुमां देवसः कीर्तिश्च मणिनासः तातुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं दधातु मे दिवसामलां ज्येष्ठाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिमहमग्ने कुले आर्द्रां पुष्करिणीं पुष्टिं स्वर्णाः हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रायकरिणीं यष्टिं पिङ्गलाः पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं कर्मफले जुष्ठां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः ग्ने त्वं पारजानौजो हस्मान् दुःखानि विश्वा पूश्च वृद्वी बहुलानौ विभवातोकाय तनयादिशयोः विश्वतु वक्तारम् ॐ शान्तिः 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 तन्नो मित्रः संवरुणः तन्नो भवत्पर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं उत्तमवादिशं मध्यमवादिशं तन्मामावीते दत्तारमावीते आवीन्मां शान्तिः नमो वाचे याचोदितायाचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामामृषयो मन्त्रकृतो मन्त्रपतयः परादुर्माहमृषीः मन्त्रकृतो मन्त्रपतीन् पराधां वैश्यदेवी वाचमुध्यासगं शिवामदस्थां जुष्ठाः देवेभ्यः सर्ममेध्यौ सर्मपृथिवी सर्मविश्वमितं जगते सर्मचन्द्रश्च सूर्यश्च सर्मब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये
सत्यं वदिष्येत अवन्तु शोभाजी पितरोडुमदन्तो ॐ शान्तिः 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 असिनोः बाहुभ्याः ऊष्णोहस्ताभ्यां विपदादिवेदं शानः छिन्नस्नात्तीबलादिवे ऊतं पवित्रेणेवाज्यम् आपस्सुन्धन्तु वैनसः भूर्भुवस्सुवो भूर्भुवस्सुवो भूर्भुवस्सुवः द्वारकहान्तिरस्तु ओम ऐं ग्लौं ऐं ॐ नमो भगवती वार्ताली वार्ताली वाराही वाराही वराहमुखी अंदे अंद्रि नमः रुद्रे रुद्रि नमः जम्बे जम्बिरि नमः मोहे मोहिरि नमः स्तंभे स्तंभिरि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्ते चक्षुर्मुखजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यं कुरु कुरु ऐं ग्लौं तहा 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 हुं अस्त्राय फट् स्वाहा ॐ श्यामलायै विद्महे अलहस्तायै धीमहि